श्री आदित्य मण्डल कवचम्। नमामि सविता देवं मण्डलस्थं च तेजसम्। आदित्यः सर्वतः पातो भास्करः सर्वतोऽवतु। शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा। नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः। मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः। स्कन्धौ पातु महातेजा बाहु पातु विरोचनः। हृदयं पातु भानुश्च उदरं पातु तेजराट्। जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः। ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः। पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः। पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत्। दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी। पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः। उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत्। जले स्थले तथाकाशे मध्ये पातु विभावसुः। भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्। आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु। शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा। नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः। मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः। स्कन्धौ पातु महातेजा बाहु पातु विरोचनः। हृदयं पातु भानुश्च उदरं पातु तेजराट्। जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः। ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः। पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः। पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत्। दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी। पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः। उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत्। जले स्थले तथाकाशे मध्ये पातु विभावसुः। भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्। आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु। शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा। नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः। मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः। स्कन्धौ पातु महातेजा बाहु पातु विरोचनः। हृदयं पातु भानुश्च उदरं पातु तेजराट् जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत् दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत् जले स्थले तथाकाशे मध्ये पातु विभावसुः भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम् आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः स्कन्धौ पातु महातेजा बाहु पातु विरोचनः हृदयं पातु भानुश्च उदरं पातु तेजराट् जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत् दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत् जले स्थले तथाकाशे मध्ये पातु विभावसुः भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम् आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः स्कन्धौ पातु महातेजा बाहु पातु विरोचनः हृदयं पातु भानुश्च उदरं पातु तेजराट् जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत् दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी पश्चिमे पातु वरुणेशो। वायव्यां पातु भास्करः, उत्तरे पातु यमदेवः, ईशान्ये पातु विश्वकृत्, जले स्थले तथाकाशे मध्ये पातु विभावसुः, भये सङ्कटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्, आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु, शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा, नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः, मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः, स्कन्धौ पातु महातेजा बाहु पातु विरोचनः, हृदयं पातु भानुश्च उदरं पातु तेजराट्, जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः, ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः, पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः, पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजित्, दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी, पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः, उत्तरे पातु यमदेवः, ईशान्ये पातु विश्वकृत्, जले स्थले तथाकाशे मध्ये पातु विभावसुः, भये सङ्कटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्, आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु, शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा, नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः, मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः, स्कन्धौ पातु महातेजा बाहु पातु विरोचनः, हृदयं पातु भानुश्च उदरं पातु तेजराट्, जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः, ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः, पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः, पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजित्, दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी, पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः, उत्तरे पातु यमदेवः, ईशान्ये पातु विश्वकृत्, जले स्थले तथाकाशे मध्ये पातु विभावसुः, भये सङ्कटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्, आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु। शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा। नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः। मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः। स्कन्धौ पातु महातेजा बाहु पातु विरोचनः। हृदयं पातु भानुश्च उदरं पातु तेजराट्। जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः। ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः। पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः। पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत्। दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी। पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः। उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत्। जले स्थले तथाकाशे मध्ये पातु विभावसुः। भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्। आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु। शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा। नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः। मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः। स्कन्धौ पातु महातेजा बाहु पातु विरोचनः। हृदयं पातु भानुश्च उदरं पातु तेजराट्। जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः। ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः। पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः। पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत्। दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी। पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः। उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत्। जले स्थले तथाकाशे मध्ये पातु विभावसुः। भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्। आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु। शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा। नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः। मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः। स्कन्धौ पातु महातेजा बाहु पातु विरोचनः। हृदयं पातु भानुश्च उदरं पातु तेजराट्। जठरं पातु विश्वेशः। कटिं पातु जगत्प्रभुः। ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः। पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः। पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत्। दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी। पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः। उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत्। जले स्थले तथाकाशे मध्ये पातु विभावसुः। भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। नमामि सविता देवं मण्डलस्थं च तेजसम्। आदित्यः सर्वतः पातु भास्करः सर्वतोऽवतु। शिरो मे पातु मार्तण्डो ललाटं पातु रविः सदा। नेत्रे पातु सहस्रांशुः कर्णौ पातु प्रभाकरः। मुखं पातु विवस्वांश्च कण्ठं पातु दिवाकरः। स्कन्धौ पातु महातेजा बाहु पातु विरोचनः। हृदयं पातु भानुश्च उदरं पातु तेजराट्। जठरं पातु विश्वेशः कटिं पातु जगत्प्रभुः। ऊरो पातु तमोघ्नश्च जानुनी पातु तिग्मगुः। पादौ पातु हरिदश्वो मे सर्वाङ्गं मृत्युञ्जयः। पूर्वे पातु सहस्रार्चिः आग्नेयां पातु अग्निजेत्। दक्षिणे पातु धर्मेशो नैऋत्ये पातु सप्तमी। पश्चिमे पातु वरुणेशो वायव्यां पातु भास्करः। उत्तरे पातु यमदेवः ईशान्ये पातु विश्वकृत्। जले स्थले तथाकाशे मध्ये पातु विभावसुः। भये संकटे घोरे पातु मां परमेश्वरः। इदम् आदित्यमण्डलस्य कवचं यः पठेत् सुधीः सर्वसिद्धिमवाप्नोति स भवेत् सुखसंयुतः। श्री आदित्यमण्डलकवचं श्री आदित्यार्पणमस्तु।